નમસ્તે શ્રી પરમ જ્યોતિ ભગવતી ભગવાન અમ્મા ભગવાન કર સાનિધ્ય નહીં શ્ରୀ પરમ જ્યોતિଙ୍କୁ ଆହ୍ୱାନ କରିବା ଏବେ ଆମେ 14 ମିନିଟ୍ର ସାଧନା ପ୍ରତିଦିନ ଏହି ସମୟରେ ମୁଁ ଆସିବି। ନମସ୍ତେ ମହାଂଶଣ। उद्यद्भानुसहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलम् तत्तत्काञ्चन सन्निभम् अगणितगुणैः पूर्णं च चिद्रूपिणम् ब्रह्मा विष्णु महेश देव मुनिदिक्पालादिभिः सेवितम् भगवन्तं पुरुषोत्तमं च परमात्मानन्द सच्चिन्मयम् भूवासं करुणानिधिं नरतनुं धृत्वा महाकरुणया लोकोद्धारणकार्यहेतुजनितं श्रीसत्यलोकाधिपं वैदर्भी निजगर्भपावनकृतं श्रीवरदराजात्मजं जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकं नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभं भगवति दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदम् कारुण्यामृतपूर्णवक्त्रजलजं मन्दस्मितं सुन्दरं पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तयेत् खम्भोमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनं वन्देऽहं कलिकल्मषघ्नमजितं दीक्षाप्रदं चिन्मयम् भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदं साक्षात्कारमहाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरं तं शरणागतवत्सलं प्रणमत भगवन्तमेवाश्रये। अनन्तोऽनन्तमहिमा परश्चानन्तविप्रमात्मानम् उद्यद्भानुसहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलम् तत्तत्काञ्चनसन्निभम् अगणितगुणैः पूर्णं च चिद्रूपिणम् ब्रह्मा विष्णु महेश देव मुनिदिक्पालादिभिः सेवितम् भगवन्तं पुरुषोत्तमं च परमात्मानन्द सच्चिन्मयम् भूवासं करुणानिधिं नरतनुं धृत्वा महाकरुणया लोकोद्धारणकार्यहेतुजनितं श्रीसत्यलोकाधिपं वैदर्भी निजगर्भपावनकृतं श्रीवरदराजात्मजं जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकं नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभं भगवति दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदम् कारुण्यामृतपूर्णवक्त्रजलजं मन्दस्मितं सुन्दरं पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तयेत् खम्भोमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनं वन्देऽहं कलिकल्मषघ्नमजितं दीक्षाप्रदं चिन्मयम् भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदं साक्षात्कारमहाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरं तं शरणागतवत्सलं प्रणमत भगवन्तमेवाश्रये। ध्यानम् उद्यद्भानुसहस्रकोटिसदृशं ज्योतिर्मयं मङ्गलम् तत्तत्काञ्चनसन्निभम् अगणितगुणैः पूर्णं च चिद्रूपिणम् ब्रह्मा विष्णु महेश देव मुनिदिक्पालादिभिः सेवितम् भगवन्तं पुरुषोत्तमं च परमात्मानन्द सच्चिन्मयम् भूवासं करुणानिधिं नरतनुं धृत्वा महाकरुणया लोकोद्धारणकार्यहेतुजनितं श्रीसत्यलोकाधिपं वैदर्भी निजगर्भपावनकृतं श्रीवरदराजात्मजं जीवाश्रमपतिं शङ्करप्रियसखं पद्मावतीनायकं नानावर्णसुवस्त्रशोभिततनुं श्रीभगवती वल्लभं भगवति दक्षिणसंस्थितं शिवमयं नानाद्भुतैर्हर्षदम् कारुण्यामृतपूर्णवक्त्रजलजं मन्दस्मितं सुन्दरं पङ्केरुहसमकोमलाङ्घ्रियुगलं भगवत्पदं चिन्तयेत्
खं भूमिर्जलवायुरग्निरधिपं चन्द्रार्कनेत्रं प्रभुं श्रीमूर्तिस्थितं वाञ्छितार्थवरदं लीलाविनोदप्रियं जीवन्मुक्तिप्रदं च मोक्षवरदम् आनन्दसन्दायिनं वन्देऽहं कलिकल्मषघ्नमजितं दीक्षाप्रदं चिन्मयं भक्त्या पूरितभक्तहृन्निवसितं भक्तिप्रियं भक्तिदम् साक्षात्कारमहाप्रसादवरदम् एकत्वबोधप्रदम् आत्मज्ञानकरं परात्परतरं चानात्ममायाहरं तं शरणागतवत्सलं प्रणमत भगवन्तमेवाश्रये। ॐ सच्चिदानंद परब्रह्म पुरुषोत्तम परमात्मा श्री परम ज्योति भगवती समेत श्री परम ज्योति भगवते नमः। ओम समस्ते सारा विश्व पाई प्रार्थना करिबा। आम पाखरे जहाँ भी शक्ति अच्छी श्री भगवती भगवान पाइछे तो आमे एबे समस्त को मुक्ति पाई साहाय्य करिबा श्री अम्मा भगवान को। सर्वदेव ज्योति अनुग्रह ज्योति दयकल ज्योति प्रेमकल ज्योति सर्वदेव ज्योति अनुग्रह ज्योति दयगल ज्योति प्रेमगल ज्योति।
ଏବେ ଆମେ ଶ୍ରୀ ଆମ୍ମା ଭଗବାନଙ୍କର ଆନନ୍ଦମୟ ସେଇ କୀର୍ତ୍ତନରେ ଯିଏ କୀର୍ତ୍ତନ ପ୍ରିୟ ତ ଆମେ ସମସ୍ତେ ମଗ୍ନ ହେଇଯିବା। सच्चिदानंद परब्रह्मा पुरुषोत्तम परमात्मा श्री भगवती पद्मा